जय जिनेंद्र दर्शकों, स्वागत है आप सभी का इस विशेष प्रसारण में, जिसमें हम आपको ले चलेंगे धर्मनगरी पन्ना में प्रथम बार भव्यातिभव्य रूप से संपन्न हुआ 5616 अकृत्रिम जिन भगवान की महाआराधना का स्वर्णिम आयोजन श्री महामहानंदीश्वर द्वीप महामंडल विधान। संत शिरोमणि आचार्य श्री विद्यासागर जी महामुनिराज से दीक्षित शिष्य अरहम ध्यान योग प्रणेता मुनि श्री 108 प्रणम्य सागर महाराज जी ससंघ के पावन सानिध्य में विगत 4 मार्च से 9 मार्च तक यह विधान विशेष भक्ति के साथ संपन्न हुआ, जिसमें शामिल होकर सैकड़ों भक्तों ने अभूतपूर्व प्रभु भक्ति की और अपना जीवन धन्य कर लिया। महोत्सव के चौथे दिन यानी 7 मार्च को सभी पुण्यशाली भक्त पंडाल में एकत्रित हुए और मंगल क्रियाओं की शुरुआत करते हुए श्रावकों ने सर्वप्रथम जिनेंद्र प्रभु का अभिषेक किया। हम सम तम तम पम पम रम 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 ह्रीं ह्रीं श्रीं श्रीं द्रां द्रां ह्रीं ह्रीं द्रावय द्रावय नमोऽर्थे भगवती श्रीमती पवित्रतर जलेन जिनयाभिषेकयामीति नमः। प्यारी प्यारी लेकर कलश को चलो, हवन प्रभु आज करेंगे। अमृत से गगरी भरो कि नवन प्रभु आज करेंगे। अभिषेक उपरांत विश्व शांति की कामना से शांति धारा भी की गई। परम पूजनीय मुनिवर श्री प्रणम सागर जी महामुनिराज सर्व संघस्य स्वास्थ्य लाभार्थम समस्त भारत वर्षे दिगंबर साधु चरणारविंदे स्वास्थ्य लाभार्थम श्री शांति धारा पुण्यार्जक परिवार से श्री रोहित कुमार जी, श्रीमती सुरभि जी, आनिया जी परिवार से श्री रजनीश चंद्र जी, रोहित कुमार जी, ओम जी समस्त परिवार से उपस्थित सर्व जनानाम सौधर्म ईशान उर्विला रानी परिवार से सौधर्म ईशान सनत कुमार महेंद्र कुबेरेंद्र परिवार से यज्ञनायक महायज्ञनायक प्रत्यंत इंद्र परिवार से उपस्थित सर्व जनानाम सभी अपने अपने नाम ले लीजिएगा। सकल दिगंबर जैन समाज पन्ना सर्व देशस्य सर्वराष्ट्रस्य सर्व समाजस्य सर्वेषां पुष्टिरस्तु, तुष्टिरस्तु, समृद्धिरस्तु, कल्याणमस्तु, सुखमस्तु, अभिवृद्धिरस्तु, कुलगोत्र धन्यानां सदास्तु, श्री सद्रम श्री बलायु आरोग्य सुर अभिवृद्धिरस्तु। ओम ह्रीं अर्हम संपूर्ण ओम ह्रीं अर्हम नमो संपूर्ण कल्याण मंगल रूप मोक्ष पुरुषाशा भवतो। ओम ह्रीं श्रीं क्लीं ऐं बड़े बाबा अर्हम नमः। ओम ह्रीं श्री अष्टप्रातियर मध्ये छत्रत्रय स्थापनं करोमि। ओम ह्रीं श्री समोसरण मध्ये चतुष्षष्टि प्रातिहार स्थापनं करोमि। शांति धारा उपरांत विधान आरंभ हुआ। सभी भक्त परिवारों ने यथास्थान विराजित होकर विधान का आनंद लिया और लोक कल्याण हेतु जिनेंद्र भगवान को अर्घ्य समर्पित किए। विधान की समस्त क्रियाएं विधानाचार्य शुभम भैया जी ने भी विधि पूर्वक संपन्न कराईं। प्रत्येक सर्व अमर से सरे बो सदयास्थितासि विसा विसा दृष्टि विसा विसाशे। श्री विद्यमान विस्तंकर अनंत आनंद सिद्ध परमेष्टि समूह अत्रे उत्तरोत्तर समूह षड्दिया वाहनन वो सन्निधि करणम। छह पद विन हीरा जगत की लग जो राशि यारी में। मेरे गुरुवर की जय जयकार, गुरुवर की जय जयकार, मेरे ऋषिवर की जय जयकार। अनंतानंद सिद्ध परमेष्टिभ्य छुता रोग विनाशनाय नैवेद्यं निर्पामति। अनंतानंद सिद्ध परमेष्टिभ्य महामोह अंधकार विनाशनाय धूप दीपं निर्पामति। श्री श्री देव शास्त्र विद्वान शंकर अनंतानंद सिद्ध परमेष्टिभ्य अष्टकर्मदानाय धूपं निर्पामति। अनंतानंद सिद्ध परमेष्टिभ्य महामोक्ष प्राप्ते फलं निर्पामति। श्री देव शास्त्र विद्वान शंकर अनंतानंद सिद्ध परमेष्टिभ्य अनर्घ पद प्राप्ते अर्घ्यं निर्पामति। विधान के मध्य भक्तों ने मधुर भजनों की मंगल ध्वनि के बीच प्रभु भक्ति का भी भरपूर आनंद लिया। भगवान कह के बुलाए रयो रे, भगवान कह के बुलाए रयो रे, प्रभु थारा ही रंग मा रंग गयो रे, रंग मा मारे, प्रभु थारा गे रंग में रंग गयो रे। आशीर्वाद दिव्य परि पुष्पांजलिं क्षिपामि। ओम ह्रीं मुनि सुव्रतनाथ जिनेन्द्राय नमः क्षितं निर्वपामिति। शरणानंद भरण दान शरण विरद विशाल। ह्रीं श्री मुनि सुव्रतनाथ जिनेन्द्राय नमः दीपं निर्वपामिति। करिसुव्रतना जिनेन्द्राय नमः कर्मदानाय धूपं निर्भवामिति महामोक्ष फल फलं निर्भवामिति। ओम श्री मुनि जिनेन्द्राय नमः निर्भवामिति। बोलो भगवान के जन्म कल्याणक महोत्सव की कृष्ण दस्याम तपो मंगल मणता श्री मुनि सुव्रतना जिनेन्द्राय नमः निर्भवामिति। हम भी यही भावना भाएंगे भगवान के चरणों में कि भगवान आप मोक्ष गए होंगे उस दिन, हम पता नहीं होंगे या नहीं होंगे, पता नहीं कहाँ होंगे, लेकिन आज आपकी साक्षी में आपके निर्वाण कल्याणक को मना करके सिद्ध करना चाहता हूँ कि मैंने भी भगवान के मोक्ष कल्याणक को मनाया है। दर्शकों, इस दिन भगवान मुनि सुव्रतनाथ जी का मोक्ष कल्याणक दिवस भी था, इसलिए सभी भक्तों ने निर्वाण कांड का पाठ करते हुए प्रभु को निर्वाण लाडू भी अर्पित किया। मंगल मंडताय श्री मुनि सुव्रतनाथ जिनेन्द्राय नमः अर्घ्यं निर्वपामीति। गातवनं नवदीपवनं भवदोतस्तातरमेघवनं नितमङ्गलवन्नं परातगुणं मुनिसुव्रतवत्सदागण घंटे बजे तन नम तन नम तन दान सजे त्रिमदंत्र अपने भव को फल लेत सही सुभावन दे सब पाप दई सुव्रत सुव्रतदायक है मुनि सुव्रत सुव्रतदायक है। वृंद तनी विनती जो यही मोय देव पद बलराज सही हम आने गई सरनायक है मुनि सुव्रत सुव्रतदायक है। गुण गणधारी शिव हितकारी। ओम ह्रीं नंदीश्वरी द्विपंचास्त जनालस्थ जिन प्रथमा समय तृतीय षठाटाय स्थापनां ह्रीं नंदीश्वरी द्विपंचास्त जनालस्थ जिन प्रथमाभ्यो नमः महामोद गर्भनाशनाय दीपं निर्पान्ति महामोक्ष फल प्राप्तै फलं निर्पान्ति। ओम नृत्यं चित्ते जिनबिंभ्यो नमः अर्घ्यं निर्पान्ति आवाहनन्। ओम ह्रीं नंदीश्वरी द्वीपे पश्चिम दिशागत अंजनगिरी प्रथमाभ्यो जन्म जन्म मृत्यु विनाशनाय जलं निर्पान्ति। द्रौपदी अस्त्रे अत्र शोभित पक्षत उत्कुपन्ति और कहाँ यह शोभित होगी अतः आप। ओम ह्रीं नंदीश्वर द्वीपे पश्चिम दिशागत अंजन दिशागत अंजनगिरी दधि मुग्गिरी जिनलस्थ जिन प्रथमाभ्यो नमः। ओम ह्रीं नंदीश्वर द्वीपे पश्चिम दिशागत अंजनगिरी दधि मुग्गिरी जिनलस्थ जिन प्रथमाभ्यो महामोक्ष प्राप्ते फलं निर्पान्ति। कृत्यं जनालय नील वर्ण दे शोभित किन्नर व्यंतर दे पूज्य जिन चित्ताय नमः निर्पान्ति। ओम अरहम पंक वर्ण देह शोभित साच व्यंतर देव पूज्य जिन चित्ताय नमः निर्पान्ति। ओम ह्रीं रम स्वरूप प्रत्यंत देव पूज्य जिन चित्ताय नमः निर्पान्ति। ओम ह्रीं भुजग प्रत्यंत देव पूज्य जिन चित्ताय नमः निर्पान्ति। ओम ह्रीं भुजग शाल्य प्रत्यंत देव पूज्य जिन चित्ताय नमः निर्पान्ति। ओम ह्रीं सर्वभद्र देव पूज्य जिन चित्ताय नमः निर्पान्ति। ओम ह्रीं रम मनोहारी देव पूज्य जिन चित्ताय नमः निर्पान्ति। ओम ह्रीं रम भूतोत्तम प्रत्यंत देव पूज्य जिन चित्ताय नमः निर्पान्ति। ओम ह्रीं शुचि नामक देव पूज्य जिन चित्ताय नमः निर्पान्ति। ओम ह्रीं प्रवचनात्मक देव पूज्य जिन चित्ताय नमः निर्पान्ति। सचिदय पूज्य जिन चित्ताय नमः निर्पान्ति। महाभीमेन्द्र सचिदय पूज्य जिन चित्ताय नमः निर्पान्ति। महादेवी द्वय पूज्य जिन चित्ताय नमः निर्पान्ति। चित्ताय नमः निर्पान्ति। जनालय सताष्ट जिन चित्ताय नमः अर्घ्यं निर्पान्ति। आनंदैक स्वभाव अहिमुति उपदेश जिन चित्ताय नमः निर्पान्ति। भवतुमिति उपदेशाय प्रदाय नमः जिन चित्ताय नमः निर्पान्ति। विभाग स्वरूप होमिति प्रदेश जिन चित्ताय नमः निर्पान्ति। तंद्रुम कल्याण है मेरा आत्म स्वभाव जिन बदला रहे ओम ह्रीं चेतन कल्पद्रुम स्वरूपोमिति उपदेश प्रदाय जिन चित्ताय नमः निर्पान्ति। चिंतन पुंज ओम ह्रीं अध्यात्म सार स्वरूपोमिति उपदेश प्रदाय जिन चित्ताय नमः निर्पान्ति। परम निज शरण स्वरूपोमिति उपदेश प्रदाय जिन चित्ताय नमः। ओम ह्रीं परम सकल कर्म क्षय करण उपदेश प्रदाय जिन चित्ताय नमः निर्पान्ति। ओम ह्रीं परम समाधि स्वरूपोमिति उपदेश प्रदाय जिन चित्ताय नमः निर्पान्ति। ज्ञान स्वरूपोमिति उपदेश प्रदाय जिन चित्ताय नमः निर्पान्ति। ओम ह्रीं अरहम महाचिंत स्वरूपोहमिति उपदेश प्रदाय जिन चित्ताय नमः निर्पान्ति। ओम ह्रीं अरहम अप्रमेय स्वरूपोहमिति उपदेश प्रदाय जिन चित्ताय नमः निर्पान्ति। उपदेश प्रदाय जिन चित्ताय नमः निर्पान्ति। उपदेश प्रदाय जिन चित्ताय नमः निर्पान्ति। औदारिक दिव्य शरीर स्वरूपोहमिति उपदेश प्रदाय जिन चित्ताय नमः निर्पान्ति। ओम ह्रीं अरहम त्रिजगत गुरु स्वरूपोहमिति उपदेश प्रदाय जिन चित्ताय नमः निर्पान्ति। ओम ह्रीं अरहम शाश्वत स्वरूपोहमिति उपदेश प्रदाय जिन चित्ताय नमः निर्पान्ति। नमः निर्पान्ति। उपदेश प्रदाय जिन चित्ताय नमः निर्पान्ति। चित्ताय नमः निर्पान्ति। ओम ह्रीं परम सर्वशुद्धानंद स्वरूपोमिति उपदेश प्रदाय जिन चित्ताय नमः निर्पान्ति। परम चक्षु दर्शनावरण विभक्ति जिन बिंब नमः निर्पान्ति। ओम ह्रीं व्यक्ति शरीर संघात नाम कर्म विमुक्त जिन बिंब अर्घ्यं निर्पान्ति। ओम ह्रीं नरक गत्यानुपूर्वी नाम कर्म विमुक्त जिन बिंब अर्घ्यं निर्पान्ति। ओम ह्रीं परम सकल दोष शून्यात्म उपदेशक जिन चित्ताय नमः निर्पान्ति। दर्शकों, इधर पंडाल में विधान चल रहा था और दूसरी ओर कुछ श्रावक पूज्य मुनि संघ को विनय पूर्वक आमंत्रित करते हुए पंडाल में लेकर आए। पंडाल में पूज्य मुनि संघ का मंगल प्रवेश हुआ तो सभी भक्तों ने यथास्थान खड़े होकर मुनि श्री का मंगल आशीर्वाद प्राप्त किया। सभी भक्तों को अपना मंगल आशीष प्रदान करते हुए पूज्य मुनिश्री मंचासीत हुए। परम पूज्य मुनिवर्षी प्रणम्य सागर जी महामुनि राज की। अरे कोई पूछे पंचम युग में भगवान कैसे होते हैं, जन हृदय वेदी के ईश्वर को गुरु प्रणम्य सागर कह देना, जन हृदय वेदी के ईश्वर को गुरु प्रणम्य सागर कह देना। और कुछ ही क्षणों बाद पुण्यशाली सौभाग्यशाली भक्तों को पूज्य मुनिश्री के पाद प्रक्षालन करने का और उन्हें शास्त्र भेंट करने का असीम सौभाग्य प्राप्त हुआ। इन मांगलिक क्रियाओं के बाद पूज्य श्री ने भक्तों को अपने मुखारबिंद से नंदीश्वर द्वीप की महिमा भी बताई। और फिर उसके साथ साथ में जो भी हमें ये साइंस पढ़ाई जाती है उसको भी पढ़ना चाहिए। तब आपको समझ में आएगा कि साइंस जो कुछ भी खोज खबर हमें करके दे रहा है उससे बहुत ज्यादा, बहुत पहले हमें सब कुछ उससे भी बहुत आगे का बताया जा चुका है। और वह साइंस के पास में इतना जरिया भी नहीं है कि वो किसके माध्यम से क्या खोजे। आखिर सैटेलाइटों से अगर हम ये समझ लें कि सब कुछ खोजने में आ गया तो फिर यही समझना पड़ेगा कि आदमी के ज्ञान से ज्यादा लेंसों का ज्ञान हो गया, एपरेटस का ज्ञान हो गया। आप सोच सकते हैं कि कभी भी जड़ पदार्थों में उतना ज्ञान नहीं हो सकता जितना ज्ञान आदमी के आत्मा के अंदर हो सकता है। तो जब आत्मा के ज्ञान से कोई चीज जानी जाती है, वो चीज जितनी विशालता रखती है वो विशालता कभी भी इन कैमरों और सैटेलाइटों और टीवी मोबाइलों से नहीं आ सकती। इसलिए जब दिमाग के थोड़े से तंतु खुल जाएं, तब आपको थोड़ा सा जैन विज्ञान समझ में आएगा। पूज्य मुनिश्री के प्रवचन के बाद माला समर्पण की क्रिया संपन्न की गई। इस दौरान सभी श्रावक श्राविकाएं बारी बारी से आए और अपनी अपनी माला समर्पण की। जनाधिपति स्वर्गावताराय मुनिसुव्रजनाय वंदनमालां समर्पयामीति नमः। कुसुम स्रगिन्दु बालार्कमत्स्य कलशाब्ज सरोम्बुराशि सिंहासनावर विमान फणीन्द्र गेह। ओम ह्रीं ऐरावत गज स्थिताय मुनिसुव्रजनाय वंदनमालां समर्पयामिति नमः। संप्राप्य नादमविशिष्य सुगंधितो यैस्तंभूषितं विदुरद्भुतभूषणाद्यैः सुव्रजनाय नमः। वंदनमालां समर्पयामिति नमः। ओम ह्रीं विपुल मत्यादि मुनि सहिताय मुनिसुव्रजनाय नमः। वन्दान्तक्रन् मुनि सहस्रयुतो जगाम मोक्षं महामुनिपतिर् मुनिसुव्रतेशः। ओम ह्रीं पंचकल्याणक पूजिताय श्री मुनिसुव्रतनाथ जिनेन्द्राय नमः। माला समर्पण के बाद विधान पुनः आरंभ हुआ और आगे के अर्घ्य समर्पित किए गए। इस बार पूज्य मुनिश्री ने भी विधान की पंक्तियों और मंत्रों का उच्चारण किया, जिसके माध्यम से उपस्थित विधानकर्ताओं का उत्साह दोगुना हो गया। ओम ह्रीं दुष्ट चिंता विनाशोपदेशक जिनचैत्याय नमः। ह्रीं अगुर लघु गुण प्राप्त आत्मोपदेशक जिनचैत्याय नमः। ओम ह्रीं धीमत गुरु जिनचैत्येभ्यो नमः। ह्रीं जिन सेवोपदेशक जिनचैत्येभ्यो नमः। ह्रीं शुद्ध मनो हेतु जिनचैत्येभ्यो नमः। ओम ह्रीं अग्निर्जरी जिनचैत्येभ्यो अर्घ्यं निर्पामति। ओम ह्रीं नंदीश्वर दीपे पश्चिम दिशागत रतिकर पर्वते स्थित कृतं जिनालयस्थ जिनचैत्य समूह तृतीय स्थापनम्। पर्वत स्थित जनलस्थ जिन समूह संसार ताप विनाशनाय चंदन निर्पामति। ह्रीं नंदीश्वर देवी पश्चिम दिशागत पूजा हो नंदीश्वर की मन जन्म पाओ मोहित मेरे प्रभु पूरे भगाया। पूजा हो नंदीश्वर की मन जन्म पाया। पूजा हो नंदीश्वर की मन जन्म पाया। ओम ह्रीं चैत्याय नमः अर्घ्यं निर्पामति। नाचे जो मन को मोर, नाचे जो मन को मोर रे, नाचे जो मन को मोर रे, पन्ना नगरिया में बस रही बदैया, नाचे जो मन को मोर रे। ओम पद्म संभूते जिन चैतन्य नमः ऋणप्राप्ति नमः ऋणप्राप्ति। ओम नियम स्तन प्राणार जिन चैतन्य नमः ऋणप्राप्ति। ओम नियम पुण्यवाचे जिन चैतन्य नमः ऋणप्राप्ति ऋणप्राप्ति चैतन्य ऋणप्राप्ति। ओम विद्या निधे जिन चैतन्य ऋणप्राप्ति। जगत चतुर्थ रतिकर पर्वत स्थित ओम ह्रीं रम शुभ लक्षण नया जिन चैतन्य नमः ऋणप्राप्ति। महाप्रज्ञा जिन चैतन्य नमः ऋणप्राप्ति। ओम यम महाभागा जिन चैतन्य नमः ऋणप्राप्ति। सायंकाल महाआरती का आयोजन हुआ। इस हेतु आरती पुण्यार्जक परिवार के सदस्य सम्मान पूर्वक रथ में सवार होकर कार्यक्रम स्थल पधारे। पुण्यार्जक परिवार की महिलाएं अपने घर से सुंदर थाल सजाकर लाईं और भगवान के समक्ष आकर संगीतमय आरती उतारी। पुण्यार्जक परिवार के अलावा अन्य भक्तों ने भी इस मंगल अवसर का लाभ उठाते हुए भक्ति पूर्वक प्रभु की आरती उतारी। अरे नवदीपों से आरती करके, नवदीपों से आरती करके, अखियाँ खुल गई निंदिया उड़ गई, अखियाँ खुल गई निंदिया उड़ गई। रा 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 रा। नवदीपों से आरती करके, नवदीपों से आरती करके, अखियाँ खुल गई निंदिया उड़ गई, अखियाँ खुल गई निंदिया उड़ गई। रा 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 रा। नवदीपों से आरती करके, नवदीपों से आरती करके। झूमे परम पद भज सुन लीजिए, पहले आरती तेरे जिन राजा औरती पार उतार योग सागर, तीजे निकल गए समय सागर, और चौथे निकल गए उत्कृष्ट सागर, चारों भैया निकल गए आहरे, चारों भैया निकल गए। कैसे धरे मन धीरा रे, चारों भैया निकल गए आहरे, चारों भैया निकल गए। आरती के बाद भैया जी ने शास्त्र प्रवचन कर उपस्थित श्रोता को मर्म ज्ञान से अवगत कराया। यह मनुष्य पर्याय कितनी दुर्लभ है कि यदि किसी व्यक्ति को चंदन की लकड़ी मिल जाए और चंदन की लकड़ी को मिलने के बाद वो जला करके उसको राख में परिवर्तित कर दे तो वो व्यक्ति समझदार माना जाएगा क्या? बोलो ना। यदि आपके आसपास के क्षेत्र में बहुत सारे हीरे निकलते हैं, यदि उन हीरों को इकट्ठा करते करते हम उन हीरों का उपयोग किसी पक्षी को भगाने में करें तो क्या हम बुद्धिमान माने जाएंगे क्या? बोलो ना। यदि हमें अमृत का प्याला मिल जाए और उस अमृत के प्याले से यदि हम अपने पैरों के कीचड़ को धोने में उस अमृत का प्याला खर्च कर देवें तो हम बुद्धिमान होंगे क्या? बोलो ना। तो दर्शकों, आज के एपिसोड में बस इतना ही। कल देखिएगा अगले दिन के दृश्य। जय जिनेन्द्र।